Subscribe. फलमिष्टान्न, ठण्डै लस्सी इत्यादीन् अर्पयतु। प्रदोषव्रतकथा पञ्चाक्षरी मन्त्रम् एवं शिव चालीसा पठी। प्रदोषपूजा सायंकाले अधिकं शुभं मन्यते, अतः प्रदोषकाले एवं पूजां कुर्वन्तु। परदिने उपवासं भङ्गयतु, प्रतिशोधात्मकानि वस्तूनि अपि परिहरन्तु। ॐ नमः शिवाय महामृत्युंजय मंत्र। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता। शिवस्तुति मंत्रदा दा स्वप्नदूषकुन दुर्गाति दौर्मनस्य दुर्भिक्ष दुर्व्यासन दुस्सहय दुर्यशासि।